ॐ श्रीगणेशाय नमः। अथ श्रीविष्णुकवचं ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं। ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः
कण्ठं कालाम्बुदश्यामः स्कन्धौ मेकंसमर्दनः नारायणो व्यान्नासाम्ये करणौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मेकंसमर्दनः नारायणो व्यान्नासाम्ये करणौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं
वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः
भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः
जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालिया रातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालिया रातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च
पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः। ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा। पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः। जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः। गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं वक्षः पातु नृकेसरी। करौ मे कालिया रातिः भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः। नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः। कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः। आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः। भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः शिरो गरुणवाहनः। मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः। सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः। ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा। पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः। जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः। गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं वक्षः पातु नृकेसरी।
करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्ण उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधस्ताच्छारङ्गभृत् सदा पादौ पातु सरोजाङ्घ्रिः जङ्घे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो व्यान्नासां मे कर्णौ केशिप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवौ मे पातु भूमीशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुणवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भ्यो वतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् इति श्रीविष्णुकवचं सम्पूर्णम्।